ಓಂ ಶ್ರೀಮನ್ಮಹಾಗಣಪತಯೇ ನಮಃ. ಓಂ ನಮೋ ಭಗವತೆ ರುದ್ರಾಯ. ನಮಸ್ತೆ ರುದ್ರಮನ್ಯವ ಉತೋತ ಇಶಾವೇ ನಮಃ. ಬಾಹುಭ್ಯಾಮುತತೆ ನಮಃ. ಯಾತೆ ರುದ್ರಶಿವಾ ತನೂರಘೋರಾಪಾಪಕಾಶಿನಿ ತಯಾ ನಸ್ತನ್ವಾಶಂತಾಮಯಾ ಗಿರೀಶಂತಾಭಿಜಾಕಶೀಃ. ಯಾಮಿಷಂ ಗಿರಿಶಂತ ಹಸ್ತೆ ಬಿಭರ್ಷ್ಯಸ್ತಾವೇ ಶಿವಾಂಗೀರಿತ್ರದಾಂಗುರುಮಾಹಿಜ್ಞಾಸೀಃ ಪುರುಷಂ ಜಗಾತ್. ಶಿವೇನ ವಚಸಾ ತ್ವಾ ಗಿರಿಶಾಚ್ಛಾ ವದಾಮಸಿ. ಯಥಾ ನಃ ಸರ್ವಮಿಜ್ಜಗಾದ ಯಕ್ಷ್ಮಜ್ಞ ಸುಮನಾ ಅಸಾತ್. ಅಧ್ಯಾವೋಚದಧಿವಕ್ತಾ ಪ್ರಾಥಮೋ ದೈವ್ಯೋऽಭಿಷಕ್. ಅಹೀಗ್ಶ್ಚ ಸರ್ವಾನ್ ಜಂಭಯನ್ ಸರ್ವಾಶ್ಚ ಯಾತು ಧಾನ್ಯೋ ಧರಾಚೀಃ ಪರಾಸುವ. असौ यस्ताम्रो आरुण उत बभ्रुस्सु मङ्गलाः. ये चैनग्रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाग्हेळ ईमहे. असौ यो वसर्पाति नीलग्रीवो विलोहितः. उतैनं गोपा अदृश्रन्नदृश्रन्नुदहार्यः स दृष्टो मृळयातिनः. नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीळुषे. अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमाः. प्रमुञ्च धन्वानस्त्वमुभयोराज्ञोर्ज्या. याश्चाते हस्त इशावः पराता भागवो वप. विज्यन्धनुः कपर्दिनो विशल्यो बाणावां उत. अनेशन्नस्य या इशाव आभुरस्य निशङ्कधिः. परीते धन्वानो हेतिरस्मान् वृणक्तु विश्वताः. अथो य ईषुधिस्तवारे अस्मन्निधे हितं. याते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः. तयास्मान् विश्वतस्त्वमायक्ष्मया परीभुज. अवतत्यधनुष्वग्सहस्राक्षशते शुधे. निशीर्या शल्यानां मुखा शिवो नः सुमना भव. नमस्त आयुधायानातताय धृष्णवे. उभाभ्यामुतते नमो बाहुभ्यां तव धन्वाने. मानो महान्तामुतमानो अर्भकं मान उक्षन्तमुतमाना उक्षितम्. मानो वधीः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिषः. मानस्तोकेतना ये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः. मानो वीरान् रुद्रभामिनो वधीर्हविष्मन्तः सदमित्वा हवामहे. नमो हिरण्यबाहवे सेनान्ये दिशां च पताये. नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पताये नमः. नमः शष्मिञ्जाराय त्विषीमते पथीनां पताये. नमो नमो हरिकेशायोपवीतिने पुष्टानां पताये नमः. नमो बभ्रुषाय व्याधिनेन्नानां पताये. नमो नमो भवस्याहेत्यै जगातां पताये नमः. नमो रुद्राय ततागिने क्षेत्राणां पताये. नमो नमः सूताय हन्त्रीवनानां पताये नमः. नमो रोहिताय स्थपताये वृक्षाणां पताये. नमो नमो भुवन्तये वारिवस्कृताय उषाधीनां पताये नमः. नमो मन्त्रिणे वाणिजाय कक्षाणां पताये. नमो नमः उच्चैर्घोषाय क्रन्दयाते पत्तीनां पताये नमः. नमः कृत्स्नायताय धावाते सत्त्वानां पताये. नमो नमः सहामानाय निव्याधिना आव्याधिनी नां पताये नमः. नमः ककुभाय निषङ्गिणे स्तेनानां पताये. नमो नमो निचेरवे परिचरायारण्यानां पताये नमः. नमो वञ्चाते परिवञ्चाते स्तायूनां पताये. नमो नमो निषङ्गिणा इषुधिमते तस्काराणां पताये नमः. नमः श्रिकायिभ्यो जिघाग्सद्भ्यो मुष्णतां पताये. नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यो विक्रन्तानां पताये नमः. नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पताये. नमो नमः इषुमद्भ्यो धन्वायिभ्यश्च वो नमः. नमः
तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्योऽस्यद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापातिभ्यश्च वो नमो नमोऽश्वेभ्यो श्वापतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगाणाभ्यस्तृग्हतीभ्यश्च वो नमः नमो गणेभ्यो गणपातिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातापतिभ्यश्च वो नमः नमो गृत्सेभ्यो गृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भगेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमो निषादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमः नमः श्वपादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपताय च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीलुष्टामाय च शूमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुराधाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णेशावे च युधिने च नमः स्वायुधाय च सुधन्वाने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमः ईर्ध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपताय च नमः उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवताराय च नमः पार्याय च वाल्याय च नमः प्रतराणाय चोत्तराणाय च नमस्तीर्थ्याय च कूल्याय च नमः शष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः किग्शिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तिने च नमः इरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्याय च हरिद्याय च नमः पाग्सव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च भिघ्नते च
नम आखिदते च प्रखिदते च नम इषुगृभ्यो धनुष्कृद्भ्यश्च वो नमः नमो वह्किरिकेभ्यो देवानाग्नहृदायेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धासस्पते दरिद्रनीललोहित आसां प्रजानामेषां पशूनां माभेर्मोरोङ्मोचानः किञ्चनामामत् इमा रुद्राय तपसे एकपर्दिने क्षयद्वीराय प्रभारामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नानातुरम् याते रुद्रशिवा तनूः शिवा विश्वाः भेषजी शिवरतस्या भेषजीतया नो मृळजीवसे परीणो हेति रुद्रस्या वृज्यात् परित्वेषस्य दुर्मतिर्महीगात् अवस्थिरा मघवद्भ्यस्तनुष्वमीध्वस्तोकायतनायाय मृळ मीढुष्टमशिवातमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसा न आचारपिनाकं बिभ्रदागाहि विकीरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रज्ञहेतयोऽन्यमस्मन्निवापन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तवा हेतयाः तासामीशा नो भगवः पराचीना मुखा आकृधि असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि अस्मिन्माहत्यरेण वेन्तरिक्षे भवा अधि तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाश्चितिकण्ठादिवग्रुद्रा उपस्थिताः तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षामाचराः तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि ये वृक्षेषु शष्पिञ्जरा नीलग्रीवा विलोहिताः तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि यो भूतानामधिपतयो विशिखासः कपर्दिनाः तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि ये पथां पाथिरक्षिणा ऐलवृदा आयुर्युधाः तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि ये तीर्थानि प्रचरन्ति सृगाहस्तानि शङ्गिणाः तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि येऽन्येषु विविध्यन्ति पात्रेषु पिबातो जनान् तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि य एतावन्तश्च भूयाज्ञसश्च दिशो रुद्रावीतस्थिरे तेषाज्ञसहस्रयोजने वधन्वा नितन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषावः तेभ्यो दश प्राचीर्दशा दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मो यश्चानो द्वेष्टितमेषाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वात इषावः तेभ्यो दश प्राचीर्दशा दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मो यश्चानो द्वेष्टितमेषाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषावः तेभ्यो दश प्राचीर्दशा दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मो यश्च